प्रिय भक्तों नमस्कार। आज दीपावली के दिन मैं आपको एक ऐसा गणेश लक्ष्मी स्तोत्र बताने जा रहा हूँ जो अत्यंत ही सरल और बहुत ही प्रभावशाली है। अगर आप इसका प्रयोग करना चाहते हैं तो आज के दिन 108 बार इस स्तोत्र का पाठ कर लीजिए, जिसके बाद यह स्तोत्र सिद्ध हो जाता है। इसके बाद आप प्रतिदिन एक बार इस स्तोत्र का पाठ करेंगे और आपको जीवन पर्यंत कभी भी धन की कमी महसूस नहीं होगी। माँ लक्ष्मी और भगवान गणेश आपके ऊपर हमेशा कृपा दृष्टि बनाए रखेंगे। आज दीपावली के दिन आप इस स्तोत्र का 108 बार पाठ अवश्य ही कर लीजिए। यह स्तोत्र सिद्ध हो जाएगा, फिर आप जीवन भर इसका प्रयोग करते रहिए। तो चलिए हम इस दिव्य गणेश लक्ष्मी स्तोत्र का पाठ करते हैं। श्री गणेश लक्ष्मी स्तोत्रम। ओम नमो विघ्नराजाय सर्वसौख्य प्रदायिने दुष्टारिष्टा विनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम् ओम राम ह्रीं हं हं हौं हः हेरंबराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम् ओम राम ह्रीं हं हं हौं हः हेरंबराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम् ओम राम ह्रीं हं हं हौं हः हेरंबराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम् ओम राम ह्रीं हं हं हौं हः हेरंबराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं
नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं
विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं
हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः।
सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव।
चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः
सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः।
इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः
तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते।
ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने
दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने
लंबोदरम महावीर्यम नागयज्ञोपशोभितम अर्धचंद्रधरम देवम विघ्नव्यूह विनाशनम। ओम ह्रां ह्रीं हं हं हौं हः हेरंबराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं हं हं हौं हः हेरंबराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं हं हं हौं हः हेरंबराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं हं हं हौं हः हेरंबराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं हं हं हौं हः हेरंबराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम्
अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्।
ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः
हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं
सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि
सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः
सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः।
इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः
तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते।
ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने
दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं हं हं हौं हः हेरम्बराय नमो नमः। सर्वसिद्धिप्रदोषे त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च्यते।